सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो वृत्वा अध्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगो सर्वम् यद्भूतं यच्च भव्यम् उतामृतत्वस्येषा नः यदन्नेनादियोहति एतावानस्य महिमा ततोऽज्यायागश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदयेत् पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्मात् विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वत वसन्त अस्यासीदाज्यम् ग्रीष्म इद्मः शरद्भविः सप्तास्यासन् परिधयः सप्त समिधः कृताः देवायज्ञम् तन्वानाः अबध्नन् पुरुषं पशुं यज्ञम् बर्हिषि प्राक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या विषयश्च ये तस्मात् यज्ञात् सर्वहुतः सम्भृतं पृषदाज्यम् अशोकस्तागश्चक्रे वायं यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वहुतः सामानि जज्ञिरे छन्दागोंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयादतः गावः जज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यदधुः प्रतिधाव्यकल्पयन् मुखं किमस्य कौ बाहु कावोरुबाल उच्येते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः पूर्वतस्य यद्वैश्यः अध्यागो शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत
अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यासीदन्तरिक्षम् शीर्ष्णाद्यौ समवर्तत तथा लोकागो अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि अस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे प्रीश्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्ट
इष्टम् मनीषाणा अमम् मनीषाणा सर्वम् मनीषाणा ॐ सहस्रशीर्षम् देवम् विश्वाक्षम् विश्वशम्भुवम् विश्वन्नारायणम् देवमक्षरम् परमम् प्रभुम् विश्वतः परमम् नित्यम् विश्वन्नारायणगुं हरिम् विश्वमेवेदम् पुरुषस्तद्विश्वमुपजीवति पतिम् विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम् नारायणम् महाज्ञेयम् विश्वात्मानम् परायणम् नारायण परम् ब्रह्म तत्त्वन्नारायणः परः नारायण परो ज्योतिरात्मा नारायणः परः यच्च किञ्चित् जगद्यस्मिन् दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययम् कविगुं समुद्रेऽन्तम् विश्वशम्भुवम् पद्मकोशप्रतीकाशकम् हृदयम् चाप्यधोमुखम् अधो इष्ट्यामि तस्यान्तु ताभ्यामुपरि तिष्ठति हृदयम् तद्विजानीयात् विश्वस्यायतनम् महत् सन्ततकोशिलाभिस्तुलम् पत्याकोशसन्निभम् तस्यान्ते सुशिरगम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महालग्निर्विश्वार्चिर्विश्वतो मुखः स्वग्रभुग्निभयम् तिष्ठन्नाहारमजरः कविः सन्तापयति स्वम् देहमापादतलमस्तकम् तस्य मध्ये वह्निशिखा अनीयोद्ध्वा व्यवस्थितः नीलतो यतमध्यस्था विद्युल्लेखे भास्वरा नीवारशोकरक्तन्वी पीताभास्यात् तनोपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवस्येन्द्रः स्वाक्षरः परमस्वराट् हृदयो सत्यम् परम् ब्रह्म पुरुषम् कृष्णपिङ्गलम् ऊर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो
तन्नो विष्णुः प्रचोदयात् विष्णोर्नुगं वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि यो अस्कभायदुत्तरगुं सधस्थं विचक्रमाणस्त्रेधोरुकायो विष्णोरराटमसि विष्णो पृष्ठमसि विष्णोश्चत्रे स्थो विष्णोस्योरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा तदस्य प्रियमभिपाथोऽस्या नरो यत्र देवयवो मरन्ति गुरुक्रमस्य सहि बन्धुरित्था विष्णो पदे परमे मध्व उत्सः तद्विष्णुस्तवते वीर्याय न भीमः कुचरो गिरिष्ठा यस्योरुषु त्रिषु विक्रमणेषु अधिक्षीयन्ति भुवनानि विश्वा परोमात्रया तनुवा प्रधाना न ते महित्वमन्वश्नुवन्ति उभे ते विद्मरजसि पृथिव्या विष्णो देवत्वम् परमस्य वित्से चक्रमे पृथिवीमेष एताम् क्षेत्राय विष्णुर्मनुषे दशस्यन् ध्रुवासोऽस्य कीलयो जनासः उरुक्षितिगुं सुजनिमाचकार देवः पृथिवीमेष एताम् विचक्रमे शतर्च सम्महित्वा विष्णुरस्तु तपसस्तवीयान् वेषगर्ह्यस्य स्थविरस्य नाम अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधानि दधे पदम् समूढमस्य पागो सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् विष्णु कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा तद्विष्णु परमं पदगुं सदा पश्यन्ति सूरयः दिवीव चक्षुराततम् तद्विप्रासो विपन्यवो जागृवागो सस्समिन्धते विष्णोर्यत्परमं पदम् हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजा चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आवह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्याम् हस्तिनाद प्रबोधिनी श्रियं देवी
देवीमुपह्वये श्रीर्मा देवीर्युधताम् कां स्वस्मिताम् हिरण्यप्राकारामार्द्राञ्ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम् तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वा निर्णुद मे गृहात् गन्धद्वारान्दुराधर्षाम् नित्यपुष्टां करीषिणी ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः काममाकोतिं वाचः सत्यमसीमहे पशूनां रूपमन्नस्य महिषी श्रयता यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनी आपसृजन्तु स्निग्धानि चिक्ली तव समे गृहे निज देवीं मातरं श्रियं वासय मे कुले आद्रायः करिणी यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आवह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम् पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व श्रिये जातः श्रिय आनिरीयाय श्रियं वयोजरितृभ्यो दधाति श्रियं वसाम अमृतत्वमायन्
भवन्ति सद्या सामिथमितद्रौ श्रिय एवैनं दच्छ्रियामादधाति सन्ततमृचावषत्कृत्यं सन्तत्यै सन्धीयते प्रजया पशुभिः य एवं वेद ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् शृण्वन्ति श्रोणाममृतस्य गोपा पुण्यामस्य उपशृणोमि वाचम् महीं देवीं विष्णुपत्नीमजोर्या प्रतीचे मे नागो हविषाय जामः त्रेधा विष्णुरुगायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षम् तच्छृणीति श्रव इच्छमाना पुण्यग्रश्लोकै यजमानाय गृह्णवती तृणाहि हृतवती सवितराधिपत्यै पयस्वतीरन्तिराशानो अस्तु ध्रुवादिशां विष्णुपत्न्यघोरास्येषाना सहसोऽयमनोता बृहस्पतिर्मातरिष्वोतवायुः सन्धुवानावात अभिनो गृह्णन्तु ष्कम्भो दिवो धरुणः पृथिव्या अस्येषाना जगतो विष्णुपत्नी शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि रतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु भवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः तन्नो मित्रः शं वरुणः सन्नो भवत्वर्यमा तन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मावीत् तद्भक्तारमावीत् आवीत् वक्तारम् ॐ
ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनो भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः नमो यासगो शिवामदस्ता दुष्टा शर्मचन्द्रश्च स्वपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्तरणमुपस्तृण मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूयासं प्राणापानो मृत्यार्मापातं प्राणापानो मामाहासिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवे यो वाचमुद्यासगोषु शान्ति शान्तिः शन्नो वातः पवतां मातरिश्वासन्नस्तपतु सूर्यः अहानिशम्भवन्तु नः शगोरात्रिः प्रतिधीयता समुषाभ्यच्छतु समादित्य उदेतु नः शिवानः शन्तमा भव सुमृगीका सरस्वती मादेव्योपसन्दृशी शिवास्तु मध्वास्तु मन्दो भूयास्ममावास्तु चित्स्मह्यवास्तु स्वभूयाद्योऽस्मान् देष्टिगम् च भयम् विष्मः प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्मम प्रतिष्ठाया शिस्मत्य प्रतिष्ठस्व भूयात् योऽस्मान् द्वेष्टियम् च वयम् विष्मः आवादवाहि भेषजम् विवादवाहि यत्रपः हि विश्वभेदयो देवानाम् दूतयीयसे
स्वाभिमौ वातो वातः सिन्धोरापरावतः रक्षन् मे अन्य आवातु परन्यवातु यद्रपः गतो वातते गृहे मृतस्य निधिर्हितः ततो नो देहि जीवसे ततो नो देहि भेषजम् ततो आवहवातो भेषजम् शम्भोर्मयो भूर्महृदे प्रणआयोगो शिलारिजत् इन्द्रस्य गृहोऽसितं प्रपद्ये सवः सहयन्मे अस्ति तेन प्रपद्ये भुवः प्रपद्ये सुवः प्रपद्ये भोर्भुवः सुवः प्रपद्ये वायं प्रपद्येनार्तान् देवतां प्रपद्ये श्मनमाखनं प्रपद्ये प्रजापते ब्रह्मकोशं ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षम् अवुर्वन्तरम् बृहदग्नयः पर्वताश्चर्ययावातः स्वस्त्या स्वस्ति मान्दया स्वस्त्या स्वस्ति मानसानि प्राणापानो मृत्योर्मापादं प्राणापानौ मामाहासिष्टं मयि मेधा मयि प्रजा मयि अग्निस्तेजो दधातु मयि मेधा मयि प्रजा मयीन्द्र इन्द्रियं दधातु मयि मेधा मयि प्रजा मयि सूर्यो भाजो दधातु यविरक्तभिः परिपातमस्मानरिष्टेभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो मामहन्तमदितिः सिन्धुः पृथिवी उदद्यौः प्रयानश्चित्र आभुवदोति सदा वृधः सखा तया सतिष्ठया घृता अस्त्वा सत्यमदानाम् मनोहिष्ठो मत्सरन्धसः दृढादिदारुदेवसो अधीनः सखीनामविता चरितॄणाम् शतं भवास्योदिभिः अयः सुवर्णा उपसेदुरिन्द्रम् प्रियमेधार्षयो नाधमानाः अपद्भान्तमोर्नो हि बुद्धिरक्षरमध्यस्मात् निधयेव बद्धान् सन्नो देवीरभिष्टय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः ईशानावार्याणाम् क्षयन्तीश्चर्षणीनाम् अभोयाजामि भेषजम् सुमित्रा न ओषधयः सन्तु दुर्मित्रास्तस्मै भूयासुर्योऽस्मान् द्वेष्टियम् च भय विष्मः आपो हि
ीक्षाम्याख्यास्यामः मात्राबलम् सामसन्तानः इत्युक्तशीक्षाध्यायः सहनौ यशः सहनौ ब्रह्मवर्चसम् अथातः सगोहिताया उपनिषदम् व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मम् महासगोहिता इत्याचक्षते अथाधिलोकम् पृथिवीपूर्वरूपम् योत्तररूपम् आकाशः सन्धिः आयुः सन्धानम् इत्यधिलोकम् अथाधिज्योतिषम् अग्निः पूर्वरूपम् आदित्य उत्तररूपम् आपः सन्धिः वैद्युतः सन्धानम् इत्यधिज्योतिषम् अथाधिविद्यम् आचार्यः पूर्वरूपम् अन्तेवास्योत्तररूपम् विद्यासन्धिः प्रवचनोऽसन्धानम् इत्यधिविद्यम् अथाधिप्रजम् माता पूर्वरूपम् विदोत्तररूपम् प्रजासन्धिः प्रजनोऽसन्धानम् इत्यधिप्रजम् अथाध्यात्मम् अधराहनः पूर्वरूपम् उत्तराहनुरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इति महासगोहिताः य एवमेतामहासगोहिता व्याख्याता वेद सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्ग्येण लोकेन यश्छन्दसा वृषभो विश्वरूपः छन्दोभ्योऽध्यमृतात् सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासम् शरीरम् मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्याम् भूरिविश्रुवम् ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतम् मे गोपाय वानाचीरमात्मनः सागोऽसि मम गावश्च अन्नपाने च सर्वदा ततो मे श्रियमावह पशुभिः सह स्वाहा आमायन्तो ब्रह्मचारिणः स्वाहा शोचने सा निःस्वाहा श्रेयान्वस्य सोऽसानि स्वाहा भगप्रविशानि स्वाहा समाभगप्रविश स्वाहा अस्मिन् सहस्रशाखे भगाहन्वयि मृजे स्वाहा यथा
प्रवतायन्ति यथा मासाहर्जरम् एवं मां ब्रह्मचारिणः धातरायन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमाभाहि प्रमापद्यस्व भूर्भुवस्सुहरिदिवायेतास्तिस्रो व्याहृतयः आसामुहस्मैतां चतुर्थी महाजमस्य प्रवेदयते महयिति तद्ब्रह्मा स आत्मा न्यन्या देवताः भूरिदिवायं लोकः भुव इत्यन्तरिक्षम् सुभरित्यसौ लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भुवगिति वायुः भुवरित्यादित्यः महगिति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिगोषिमहीयन्ते भूरिति वारुचः भुव इति सामानि सुभरिति यजुर्गोषि मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुवयित्यपानः भुवरिति व्यानः महयित्यन्नम् अन्नेन वाव सर्वे प्राणामहीयन्ते आवा एताश्चतस्रश्चतुर्था चतस्रश्चतस्रो व्याहृतयः आयो वेदा वेदब्रह्मा सर्वेऽस्मै देव बलिनामर्हन्ति स य एषोऽन्तर्हृदय आकाशः अस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके य एषस्तन इवावलम्बते सेन्द्रयोनिः यत्रासौ केशान्तो विवर्तते यपोऽग्यधीर्गगपाले भूरित्यग्नौ प्रतिष्ठति भुवगिति वायौ सुवरित्यादित्ये महगिति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरम् ब्रह्म सत्यात्मप्राणारामम् मन आनन्दम् शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्व पृथिव्यन्तरिक्षन्योर्दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अथाध्यात्मम् प्राणो व्यानो
पानवुदानः समानः चक्षुश्रोत्रं चर्ममागो सर्गस्नावास्थिमज्जा एतदधिविधाय ऋषिरवोचत् इदगो सर्वम् पान्ते नैव दग्धस्पृणोतीति ओमिति ब्रह्मा ओमितीदगो सर्वम् ओमित्येतदनुकृतिः स्मवाप्यो श्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओमोषोमिति शस्त्राणि शगोसन्ति ओमित्यध्वर्यः प्रतिकरम् प्रतिगृह्णाति ओमिति ब्रह्मा प्रसूति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मणः प्रवक्ष्यन्नाह ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति कृतं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीतरः तम इति तपो नित्यः पौरुषिष्टिः स्वाध्याय प्रवचने वेति नाको मौद्गल्यः तद्धितपस्तद्धितपः अहं वृक्षस्य रेरिवा कीर्तिः पृष्ठं गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि प्रविणगो सवर्चसम् सुमेधामृतोक्षितः त्रिशङ्कर्वेदानुभचनम् वेदानोच्याचार्यो देवासिनमनुषास्ति सत्यं वद धर्मं चरा स्वाध्यायान् मा प्रमदः आचार्याय प्रियं धनमाहृत्य प्रजातन्त्रं मा व्यवच्छेत्सि सत्यान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् भूत्येन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यम् देवपितृकार्याभ्यान्न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव ज्ञान्यनवद्या
यानि कर्माणि तानि सेवितव्यानि न इतराणि यान्यस्माकं सुचरितानि यानि त्वयोपास्यानि न इतराणि ये चास्मच्छ्रेयागुंसो ब्राह्मणाः तेषां त्वयासनेन प्रश्वसितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् प्रिया देयम् धिया देयम् संविदा देयम् अथ यदि ते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः अलोक्षा धर्मकामाः स्युः यथा ते तत्र वर्तेरन् तथा तत्र तथाभ्याख्यातेषु ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः अलोक्षा धर्मकामाः स्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेथाः एष आदेशः एष उपदेशः एषा वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम् शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्नो इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मामावीत् तद्वक्तारमावीत् आवीन्मा वक्तारम् ॐ शान्तिः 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 ब्रह्मविदाप्नोति परम् तदेशाभ्युक्ता सत्यम् ज्ञानमगन्धम् ब्रह्मा यो वेदनिहितं गुहाय परमे व्योमनन् सोऽश्नुते सर्वान् कामान् सः ब्रह्मणा विपश्चिदेति तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः आकाशात् वायुः वायोरग्निः अग्नेरापः अभ्यः पृथिवी पृथिव्या ओषधयः ओषधीभ्योऽन्नम् अन्नात् पुरुषः एष पुरुषोन्नरसमयः तस्येदमेव शिरः दक्षिणः पक्षः अयमुत्तरः पक्षः अयमात्मा इदं बुद्धं प्रतिष्ठा तदप्येष श्लोको भवति अन्नाद्वै प्रजाः प्रजायन्ते याः काश्च पृथिवीश्रिताः
अथ अन्नेनैव जीवन्ति अथैनदपि यञ्जन्ततः अन्नदो हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते सर्वं वैतेन्नमाप्नुवन्ति येन्नं ब्रह्मोपासते अन्नदो हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते जातान्यन्नेन वर्धन्ते अद्यतेति च भूतानि तस्मादन्नन्तदुच्यत इति तस्माद्वा एतस्मादन्नरसमयात् अन्योन्तरात्मा प्राणमयः येनैष पूर्णः सर्वायेष पुरुषविध एव अस्य पुरुषविधता अन्वयं पुरुषविधः अस्य प्राण एव शिरः यानो दक्षिणः पक्षः अपान उत्तरः पक्षः आकाश आत्मा पृथिवीपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति आनन्देव अनुप्राणन्ति मनुष्याः पशवश्च ये ज्ञानो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते सर्वमेव त आयुर्यन्ति ये प्राणं ब्रह्मोपासते ज्ञानो हि भूतानामायुः तस्मात् सर्वायुषमुच्यत इति अस्यैष एव शारीर आत्मा यः पूर्वस्य तस्मात् वा एतस्मात् अन्योन्तर आत्मा मनोमयः येनैष पूर्णः सर्वायेष पुरुषविध एव अस्य पुरुषविधता अन्वयं पुरुषविधः अस्य यदुरेव शिरः दक्षिणः पक्षः उत्तरः पक्षः आदेश आत्मा सर्वाङ्गिरसः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति
ॐ सहस्रशीर्षा पुरुषः सहस्राक्षसहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदनो सर्वम् यत्पूर्णैश्च फल्यम् उदामृतत्वस्येषानः यदन्नेनाधिरोहति एतावानस्य महिमा अतो ज्यायागस्य पुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतम् दिवि त्रिपादोर्ध्वोदयेत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वम् व्यक्रामत् शासनानशने अभि तस्माद् विराजयत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्मयुध्मशरध्वरिः सप्तास्यासन्परिधयः त्रिसप्तसमिधः कृताः देवायज्ञन्तन्वानाः अबध्रन् पुरुषम् पशुम् तैयज्ञम् बलिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्त साध्यादिषयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतम् वृषभाज्यम् अशोकस्तागश्चक्रेवायव्याने आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः ऋषस्वामानि यज्ञिरे छन्दागोऽसि यज्ञिरे तस्मात् यजस्तस्मादजायत तस्मादश्व अजायन्त ये चोभयादतः गावो हजज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषम् व्यदधुः अतिभाव्यकल्पयन् पर्याप्यानन्तराय सर्वस्तोमोऽतिरात्रोत्तममहद्भवति सर्वस्याप्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति हरिः ओम् விளையாடு முழையும் கொண்டே பழங்கொண்டு
எத்தனை போதுமிருந்த என்னை அடைந்த குரங்கு விளையாட முடியும் கொண்டு பழங்கொண்டு எத்தனை போதுமிருந்த இன்னமராவரம் சாய்த்தாய் நீ பிறந்த நிறுவோன கண்டு பின்னயம் இல்லார் என்ன